अस्याम ईपीजी संस्कृत पाठशालायां भवतां स्वागतं करोमि। अहं रामकुमार शर्मा अस्मि। राष्ट्रीय संस्कृत संस्थाने जयपुर परिसरे साहित्यम् अध्यापयामि। अहं मुख्यरूपेण साहित्यस्य प्राध्यापकः। अत्र भवतां स्वागतम् अस्ति। अद्य पाठ्यांशस्य नाम वर्तते रसस्य उद्गमः विकासश्च। पूर्वस्मिन् पाठे मया काव्यलक्षणस्य, काव्यकारणस्य, काव्यभेदस्य च उद्भवस्य विकासस्य च विषये कश्चन संक्षेपेण विचारः प्रतिपादितः। अस्तु, अत्र मुख्यरूपेण चत्वारः बिन्दवः पाठ्यांशतत्त्वानि वा प्रतिपाद्यन्ते। तत्र प्रथमं वर्तते रसस्य महत्त्वं, रसस्य उद्गमः, रसस्य विकासः, रसस्य भेदाश्च। रसस्य महत्त्वं। काव्यशास्त्रे रसशब्देन कश्चन लोकोत्तरः आनन्दः सिद्धान्तरूपेण गृह्यते। यम् आनन्दं सहृदयाः काव्यात् अधिगच्छन्ति। रसः वस्तुतः काव्यस्य वर्तते आत्मा। रसं विना काव्यस्य कस्यचिदपि अंशस्य शब्दार्थादेः प्रवृत्तिः न भवति। रसस्य स्वरूपं भरतमुनिना प्रतिपादितम् इति पूर्वं कथितम् एव। तेनैव नाट्यशास्त्रे प्रतिपादितं न हि रसादृते कश्चिदर्थः प्रवर्तते, कश्चिदपि अर्थः रसं विना न प्रवर्तते। रसः वर्तते आत्मभूतः। अन्यत्रापि प्रतिपादितं यत् रसध्वनिर्न यत्रास्ति तत्र बन्ध्यं विभूषणं। मृताया मृगशावाक्ष्याः किं फलं हार संपदा। मृता काचन यंगना वर्तते, यदि सा विविधैः अलङ्कारैः अलङ्क्रियते तदा अलङ्काराणां दुरुपयोगः भवति। तथैव रसाभावे शब्दार्थादयः ये सन्ति ते मृषा एव भवन्ति। सिद्धान्तरूपेण भवद्भिः ज्ञातव्यं यत् काव्यशास्त्रे विभावेन अनुभावेन व्यभिचारिणा च अभिव्यक्तः सहृदयस्य स्थायी भावः रसशब्देन गृह्यते। अर्थात् रसः तादृशः अनुभवः अस्ति यः लोकोत्तरानन्दस्वरूपः अनुभवः असौ वर्तते, यत्र विभावानुभाव व्यभिचारिणोऽपि ज्ञायन्ते। समूहालम्बनात्मकं ज्ञानमपि रसः उच्यते, यतो हि विभावादि विशिष्ट रत्यादि एव रसशब्देन प्रतिपाद्यते। काव्यस्य परमं प्रयोजनं वर्तते रसाभिव्यञ्जनं। यदि काव्यं न कञ्चित् समाह्लादयति तर्हि तत् काव्यमेव न भवति। परमं प्रयोजनं वर्तते रसः। इदानीं विचारयामः, काव्ये यः रसः अस्ति तस्य रसस्य उद्गमः कुतः जातः। अहं तु पुनः कथयिष्यामि, वेदादेव सर्वं प्रवर्तते। अतः रसस्य सत्ता, रसशब्दस्य प्रयोगाश्च नैकधा श्रुतौ वेदेषु लभ्यन्ते। तत्र एकं ऋग्वेदमन्त्रं पश्यन्तु भवन्तः। धनञ्जयः पवते कृत्व्यो विप्रो कविः काव्येन। एवं तत्र रसशब्दस्य प्रयोगः अत्र कृतः वर्तते। यो वः शिवतमो रसः
अत्र जलरसः जले वर्तमानः रसः शिवतमः उक्तः। अनेन किं जातं यत् यथा जलगतः रसः शिवतमः शिवस्वरूपः वर्तते, कल्याणकरः वर्तते, तथैव काव्यगतः रसः अपि शिवस्वरूपः, आत्मस्वरूपः, चित्स्वरूपः। अतएव अग्रे विचारः जातः भग्नावरण चित् रसः अथवा चित् विशिष्ट रत्यादि स्थायी भावः रसः इति जातम् अस्ति। एवं वर्तते यत् प्रजापतिः छन्दोरसं पाययितुं छन्दसि रसम् आहितवान्। छन्दसां रसो लोकान् अपि एष्यति इति तं पश्चात् छन्दोभिः पर्यगृह्णात् इति छन्दसि प्रजापतिना रसाधानं सत्पथ ब्राह्मणे विचारितं वर्तते। सत्पथ ब्राह्मणे रसाधानं छन्दसि रसस्य आधानं विचारितं वर्तते। एवं तत्रैव उक्तम् आत्मनः भेदाः रसभेदेनैव स्वीकृताः। यथा यावान् उवे रसः तावान् आत्मा, यावन्तः रसाः भवन्ति तावन्तः भवन्ति आत्मानः। रसशब्देन आनन्दः, यः आत्मानन्दः वर्तते, आत्मा वर्तते आनन्दस्वरूपः, सोऽपि रसशब्देन निगदितः। तैत्तिरीयोपनिषदि इति सर्वे जानन्ति रसो वैशः रसं हि एवायं लब्ध्वा आनन्दी भवति। एवं रसशब्दस्य परमात्मा, आत्मा एवं च अर्थः वेदे विराजते। एतेन किं जातं रसस्य वेदमूलकत्वं ध्वनितं भवति। रसेन यथा आत्मभेदः भवति, परमात्मानं विना किमपि न अस्तित्वं लभते, तथैव रसं विना काव्यस्य किञ्चनापि तत्त्वम् अस्तित्वं न लभते। रसः एव काव्यरूपेण वस्तुतः परिणतो भवति। श्लोकः श्लोकत्वमागतः इत्यादिना रसस्य महत्त्वम् आनन्दवर्धनेनापि पश्चात् प्रतिपादितम्। एवं कालिदासेनापि पूर्वं प्रतिपादितं यत् निषादविद्धाण्डज दर्शनोत्थः श्लोकत्वमापद्यत यस्य शोकः। व्याकरणे भ्वादिगणे चुरादिगणे च रस धातुः पठ्यते। तत्र प्रथमः अस्ति रसशब्दे, भ्वादिगणे अस्ति रसशब्दार्थकः रसशब्दः। एवं चुरादिगणे वर्तते रस आस्वादन स्नेहनयोः। एवं रसशब्दस्य सम्बन्धः शब्देनापि भवति एवं अर्थेनापि भवति। आस्वादः क्रियते अर्थस्य। एवं अतएव पश्चात् शब्दार्थाभ्यां रसस्य अभिव्यक्तिः उक्ता। प्रजापतिनापि शतपथ ब्राह्मणे उक्तं छन्दः रूपे शब्दे रसस्य आधानं कृतम्। एतेन सूच्यते यत् रसस्य सम्बन्धः शब्देनापि विराजते। रसशब्दस्य काव्यशास्त्रे अनेकार्थेषु प्रयोगः वर्तते। क्वचित् रसशब्दस्य प्रयोगः भवति अस्थायी भावस्य कृते, क्वचित् रसशब्दस्य प्रयोगः भवति आस्वादस्य कृते, क्वचित् पारिभाषिकः यः रसशब्दः विभावाभिव्यक्तः स्थायी रूपः अस्ति तस्यापि भवति। रसनं रसः इति भावे व्युत्पत्तिः कर्तुं शक्यते, तर्हि आस्वादः एव रसः। पश्चात् साहित्य दर्पणकारेण आस्वादस्य रसत्वं प्रतिपादितं। तत्र रसः आस्वाद्यते इति यः प्रयोगः अस्ति स प्रयोगः तु भाक्तः कर्मकर्तरी वा स्वीकृतः। रसशब्दवाच्यः आस्वादः एव वर्तते, रसास्वादयोः अभेदः वर्तते। एवं तत्र प्रतिपादितं विराजते। एवं रस्यते इति रसः इति व्युत्पत्त्या साहित्य दर्पणेपि प्रतिपादितं यः आस्वाद्यते सोऽपि रसशब्देन। अतः भावाभाषादयः अपि अस्केवलः स्थायी भावः अपि रसशब्देन गृह्यते। एवं काव्यप्रकाशे यदुक्तं रसास्वादन समुद्भूतम् आनन्दम्, अत्र रसशब्देन तत्र स्थायी भावस्यापि ग्रहणं व्याख्यातृभिः एवं वस्तु। एवं रसशब्दस्य शब्दार्थेन सह शब्दार्थाभ्यां यः सम्बन्धः वर्तते स सम्बन्धः व्याकरणेनापि सूच्यते। एवं वयं रसस्य उद्गमविषये समासेन वक्तुं शक्नुमः
यत् अयं वेदोद्गमः वर्तते रसस्य विकासः इति। रसस्य विकासः पश्चात् अनेक रूपेण जातः। तत्र भरतमुनिः एव वस्तुतः रससूत्रस्य प्रतिपादकत्वेन रसस्य विषये प्रथमः विचारकः वर्तते। नाट्यशास्त्रे 49 भावाः स्वीकृताः सन्ति। तत्र नाट्ये 8 रसाः स्वीकृताः, किन्तु नाट्यशास्त्रस्य बहवः पाठाः लभ्यन्ते। तत्र शान्तस्यापि क्वचित् चर्चा वर्तते, एवं क्वचित् चर्चा भवति वत्सलस्यापि। तो एतदस्तु, किन्तु प्रधानरूपेण तत्र विवादः अग्रे जातः कि नाट्ये शान्तरसः भवति अथवा न भवति, एतत् अन्यत् वर्तते। किन्तु शान्तस्यापि चर्चा तत्र नाट्यशास्त्रे स्वीकर्तुं शक्यते। अस्य रसस्य विषये भरतमुनिः प्रतिपादयति न हि रसादृते कश्चिदप्यर्थः प्रवर्तते। यथा वृक्षस्य मूलं बीजं तथैव रसः काव्यस्य मूलं वर्तते, बीजं विराजते। तत्र कथितं वर्तते नाट्यशास्त्रे यथा बीजात् भवेद् वृक्षो बीजात् पुष्पफलं यथा तथा मूलं रसाः सर्वे तेभ्यो भावाः व्यवस्थिताः। रसः एव मूलं वर्तते। नाट्यशास्त्रस्य एका टीका भवति अभिनव भारती। तस्याम् अभिनव भारत्यां रसस्य काव्यमूलत्वम् अर्थात् रसः काव्यस्य मूलं वर्तते इति प्रतिपादितं। तत्रत्या पंक्तिः विराजते, तदेवं मूलं बीजस्थानीयात् काव्यात् कविगतो रसः। रसरूपात् बीजात् वृक्षः उत्पद्यते, वृक्षः वर्तते काव्यं, ततो वृक्षस्थानीयं काव्यं। तत्र पुष्पादिस्थानीयः अभिनयादि नटव्यापारः, तत्र फलस्थानीयः सामाजिक रसास्वादः, तेन रसमयमेव विश्वम् इति तत्र प्रतिपादितम् अभिनव भारत्यां। लक्ष्मीरिव बिना त्यागात् न वाणी भाति नीरसा इति वचनेन काव्ये रसमहत्वस्य प्रतिपादिके अग्निपुराणे रसाः सविस्तरं विचारिताः सन्ति। तत्र स्थायी भावः रसः इति एतावत् जातं, किन्तु अग्निपुराणे किमपि रसस्वरूप विषये अन्यत् वर्तते। तत् अस्ति यत् परमात्मनः सकाशात् अहंकारः उत्पद्यते, अहंकारात् यभिमानः जायते, यभिमानात् रत्यादीनाम् उद्भवो भवति, व्यभिचार्यादिभिः परिपोषश्च भवति। एवं यभिमानात्मकः तत्र रसः प्रतिपादितः वर्तते अग्निपुराणे। तत्र श्लोकाः केचन सन्ति। अक्षरं ब्रह्म परमं सनातनमजं विभुं वेदान्तेषु वदन्त्येकं चैतन्यं ज्योतिरीश्वरम् आनन्दः सरसस्तस्य व्यज्यते कदाचन व्यक्तिः सा तस्य चैतन्य चमत्कार समाह्वया आद्यस्तस्य विकारो यः सोऽहंकार इति स्मृतः ततोऽभिमानः तत्रेदं समाप्तं भुवनत्रयं यभिमानाद् रतिः सा च परिपोषम् उपेयुषी व्यभिचार्यादि सामान्यात् श्रृंगार इति कथ्यते। एवं अभिमानः रसः पश्चात् भोजराजेनापि अहंकारः एव रसः प्रतिपादितः सरस्वती कंठाभरणे। रत्यादयः स्थायिनः अहंकारादेव उत्पद्यन्ते, अतः अहंकारः एव रसस्वरूपेण स्वीकृतः। तत्र सरस्वती कंठाभरणे वर्तते रसोभिमानः अहंकारः श्रृंगार इति गीयते काव्ये। अतएव तेन तिस्रः उक्तयः स्वीकृताः, वक्रोक्तिश्च रसोक्तिश्च स्वभावोक्तिश्चेति वाङ्मयम् इति। श्रृंगार प्रकाशे तेन श्रृंगार शब्दस्य अर्थः पृथक् कृतः। श्रृंगार शब्देन वयं जानीमहे यत् रतिस्थायी भावकः श्रृंगार पदवाच्यः, किन्तु तथा नास्ति भोजमते। श्रृंगार शब्देन स कंचन अहंकारम् अहंकार विशेषं मन्यते। असौ अहंकार विशेष एव रसः वर्तते
स एव श्रृंगार पदवाच्य श्रृंगम ईयर्ति चरमं सीमानं च प्राप्नोति। काव्यं यदा वयं पठामः तदा तत्र किं भवति, रामस्य दुष्यन्तस्य च अहंकारः अस्माभिः आस्वाद्यते। अयं सीता विषयक रतिमान् अस्ति एवं अहं सीतां प्रति अनुरक्तः अस्मि, एतादृशः च अहंकारः वर्तते अनुकार्ये स एव आसाद्यते। अस्तु, तर्हि अहंकारः अपि एव रसशब्देन कथितः। एवं रसस्वरूप विषये कथं विचारः विकसन् वर्तते इति भवन्तः द्रष्टुं शक्नुवन्ति। रत्यादि स्थायी भावरसः, तदनन्तरम् अभिमानः रसः, अहंकारः रसः इति विचारः जातः। रसः ज भवति स वाच्योपि भवति एवं विभावादिभिः प्रतिपाद्योपि भवति। रसस्य वाच्यतायामपि रसत्वं न हीयते इति प्रतिपादयति उद्भटः। उद्भटस्य ग्रन्थः वर्तते काव्यालंकार सारसंग्रहः। तस्मिन् काव्यालंकार सारसंग्रहे स कथयति यत् रसः ज भवति स रसः स्थायी भावेनापि स रसः स्वशब्देनापि निगद्यते, तत्र कारिका विराजते। असौ प्रतिपादयति यत्र रतिशब्देन, कामशब्देन, कन्दर्पशब्देनापि यत्र रतेः प्रतिपादनं भवति तत्रापि रसत्वं न हीयते। तत्र एकम् उदाहरणं तेन दत्तम्। उद्भटस्य श्रूयते यत् 50 सर्गात्मकं कुमारशम्भव नामकं काव्यम् आसीत्। तत्र स वदति इति भावयतस्तस्य समस्तान् पार्वती गुणान् संभृतानन्त संकल्पः कंदर्पः समजायत। एवं कंदर्प शब्देन अत्र स्वशब्देन उन्मीलनं कृतम् इति प्रतिहारेन्दुराजः तत्र प्रतिपादयति। एवं अस्य मते रसस्य वाच्यत्वम् अपि भवति। किन्तु पश्चात् ध्वनिवादिभिः रसस्य वाच्यत्व स्थले दोषः स्वीकृतः। स्वशब्दवाच्यत्वनामा कश्चन रसदोषः स्वीकृतः। एवं वाच्यता विषये रसस्य, व्यङ्ग्यता विषये च विचारः जातः। भरतमुनिना रसस्य प्राधान्यम् उक्तं, किन्तु पश्चात् अलङ्कारवादिनः ये भामहादयः आसन् ते रसमपि अलङ्कारमेव स्वीकृतवन्तः। रसवत् शब्देन रसः अपि तैः गृहीतः। रसवत् शब्दः वस्तुतः काव्यमेव बोधयति। रसः वर्तते अत्र इति रसवत् काव्यमेव बोधयति। तत्र अलङ्कार शब्दः भाक्तः अस्ति इति तत्र प्रतिपादितं वर्तते। प्रतिहारेन्दुराजेन एवं तत्र प्रतिपादितं वर्तते। अलङ्कार संप्रदाये रसः अलङ्कार रूपेण स्वीकृतः। अलङ्कार्य रूपेण शब्दार्थ लक्षणं यत् काव्यं वर्तते तत् काव्यमेव स्वीकृतं। किन्तु यदा ध्वनि सिद्धान्तः समागतः आनन्दवर्धनस्य, तदा प्रधानीभूतस्य रसस्य अलङ्कार्यता एव स्वीकृता। रसस्य स्वरूपम् अपि तेन प्रतिपादितं वर्तते। मम्मटेन कार्याणि सहकारीणि यानि च रत्यादे स्थायिनो लोके तानि चेन्नाट्यकाव्ययो विभावानुभावास्तत्कथ्यन्ते व्यभिचारिणः। व्यक्तः सतैर्विभावाद्ये स्थायी भावो रसः स्मृतः। रसस्य स्वरूप विषये 11 मतानि पश्चात् प्रतिपादितानि सन्ति रसगंगाधर कारेण। तत्र मतानि सन्ति भगना वर्णया चिता प्रकाश्यमानः व्यज्यमानः रत्यादि रसः इति प्रथमं मतं वर्तते अभिनवगुप्तादीनां। तदनन्तरं भोजकत्व व्यापारेण सत्त्वोद्रेके सति भुज्यमानः च रत्यादि वर्तते स रसः इति भट्टनायकस्य द्वितीयं मतं। भावना विशेष रूपस्य दोषस्य महिम्ना कल्पित दुष्यन्तत्वादीना समाच्छादिते सहृदयात्मनि समुत्पद्यमानः अनिर्वचनीयः वेदांत शास्त्र सम्मतः अयं रसस्वरूप सिद्धांत समुत्पद्यमानः अनिर्वचनीयः शकुन्तला विषयकः रत्यादि भाव एव रसः। एवं तृतीयं मतं तत्र वर्तते। चतुर्थं मतम् अस्ति यत् भावना विशेषस्य दोषस्य महिम्ना सहृदयात्मनि अहं शकुन्तला विषयक रत्यादिमान् इति यः मानसः बोधः अस्ति स एव रसः अस्ति। एवं नटे समारोप्य आस्वाद्यमानः
विभावेन जनितः अनुभावैः प्रत्यायितः संचारिभिः परिपोषितः दुष्यन्तादि अनुकर्ति गतः एव रत्यादि रसः अस्ति इति पंचमं मतं वर्तते। एवं चित्रतुर्गादि न्यायेन दुष्यन्तत्वादिना गृहीते नटे अविद्यमानोपि सहृदयानां वासनया कृत्रिमैरपि कृत्रिमतया च ज्ञातैः विभावादिभिः अनुमीयमानो रत्यादि रस इति संकुकस्य षष्ठं मतं। सम्मिलिताः विभावादयः एव रसशब्देन वाच्याः इति सप्तमं मतं। विभावादिषु यः चमत्कारी भवति स एव रसः इति अष्टमं मतम्। एवं भाव्यमानः विभावः एव रसः, भाव्यमानः अनुभावः एव रसः, भाव्यमानः व्यभिचारी एव रसः। एवं कृत्वा तत्र एतानि मतानि प्रतिपादितानि सन्ति। एवं रसस्वरूप विषये अनेकानि मतानि विराजन्ते। ये वैष्णवाः भवन्ति तैः वैष्णवैः अपि रसस्वरूपः निरूपितः। तत्र भक्तेः एव प्राधान्यं तत्र स्वीकृतं वर्तते। भक्तिः एव तथाविधः रसः स्वीकृतः अस्ति। एवं अपरः बिन्दुः भवति रसस्य भेदाः। रसस्य भेद विषयेपि नैके विचाराः तत्र कृताः सन्ति। तत्र नाट्यशास्त्रे दशानां च रसानां संख्या शृङ्गारादयस्तु अष्टौ सन्त्येव। तत्र वात्सल्यम् अपि शान्तः अपि रसः तत्र स्वीकृतः वर्तते, शान्तः अपि। एवं भामहेन दण्डिना च प्रेयो रसः अपि सूचितः। रुद्रतः कथयति स्नेह प्रकृतिकः प्रेयान्। दशरूपके धनञ्जयेन मृगया रसः अपि अक्षरसः अपि मृगयाक्षादयो रसाः अपि तत्र सूचिताः सन्ति। 12 अक्षरसः तत्र प्रतिपादितः वर्तते। नाट्यदर्पणे रामचन्द्रगुणचन्द्राभ्यां किं कृतं लौल्यरसस्यापि चर्चा कृता। एवं तत्र लौल्य व्यसन दुःख सुखरूपाः 4 अन्येपि रसाः उक्ताः। भोजेन सरस्वती कंठाभरणे उद्दात उद्धत रसोऽपि सूचितौ। हरिपालेन संगीत सुधाकरे ब्राह्मरसः प्रतिपादितः। भानुदत्तेन रसतरङ्गिन्यां मिथ्यावासना मायारसः इति मिथ्याज्ञानम् अस्य स्थायी भावः इति वचनेन मायारसः अपि सूचितः। अनुयोगद्वार नामके जैन ग्रंथे ब्रीडनकरसस्यापि चर्चा वर्तते। ब्रीडनकरसः रूपगोस्वामिना भक्तिरसः च अभिहतः। एवं मायादयोपि रसाः काव्यशास्त्रे निरूपिताः सन्ति, किन्तु सिद्धान्तरूपेण काव्यशास्त्रे 9 एव रसाः स्वीक्रियन्ते। शान्तस्य विषयेपि कश्चन विवादः अस्ति। नाट्ये भवतु अथवा न भवतु, किन्तु पश्चात्तनैः मनीषिभिः सिद्धान्ततया स प्रतिपादितः यत् शान्तस्य नाट्येपि स्वीकारे न कश्चन दोषः। यतोहि रसः सहृदय विषयः वर्तते। सहृदयः एव रसम् अनुभवति, न तु नटः। अतः यद् भयात् कि नटः यः अस्ति स कञ्चित् रसं न अनुभवति, अतः स शान्तरसस्य प्रदर्शनं कर्तुं न शक्नोति इति तेषां युक्तिः आसीत् यत् नाट्ये शान्तरसो न भवतु, नटः विरक्तः न भवति, निर्वेदं नानुभवति। किन्तु पश्चात्तनैः सयुक्तिकं खण्डितं यत् नटः कञ्चनपि रसं न स्वदते। शिक्षाभ्यासादि मात्रेण यथा रत्यादि भावानाम् अभिनयद्वारा प्रकाशनं करोति, तथैव अयं शान्तरसोऽपि नटेन प्रकाशयितुं शक्यते। एवं रसभेद विषये नाना विचाराः सन्ति। इदानीम् अन्यः बिन्दुः अत्र विचार्यते। रसानां प्रकृति विकृति भावः। केचन रसाः प्रकृतिरूपाः, केचन रसाश्च विकृतयः भवन्ति। तत्र नाट्यशास्त्रे प्रतिपादितं यत् शृङ्गारः, रौद्रः, वीरः, बीभत्सश्च इति 4 रसाः प्रकृतिरसाः सन्ति। एतेभ्यः एव 4 रसानां समुद्भवः भवति। तत्र कारिका वर्तते। शृङ्गारात् हि भवेत् हास्यः, रौद्रात् तु करुणो रसः, वीरात् चैवाद्भुतोत्पत्तिः, बीभत्साच्च भयानकः।
एतेन किं प्रतिपादितम्? एवं शृङ्गारादयो हास्यादीनां प्रकृतयः हास्यादयश्च शृङ्गारादीनां विकृतयः। अत्र चत्वारः एव रसाः प्रकृतयः, चत्वारः विकृतयः। अत्र कारणं किं वर्तते? चतुर्णामेव प्रकृतित्वे किं निमित्तम् इति दशरूपकारः धनञ्जयः प्रतिपादयति। धनञ्जयः वदति शृङ्गारस्य आस्वादे मनसः चित्तस्य विकासः भवति, वीरस्य आस्वादे चित्तस्य विस्तरः भवति, बीभत्सस्य आस्वादे क्षोभः भवति, एवं रौद्रस्य आस्वादे विक्षेपश्च भवति। एवं चतस्रः दशाः जायन्ते। अतएव एताः चतस्रीः दशाः समाश्रित्य हास्य अद्भुत भयानक करुणरसत्वेन चत्वारः शृङ्गारादीनां विकृतयः रसाः स्वीकृताः। तत्र दशरूपकस्य काश्चन पङ्क्तयः सन्ति, ताः भवन्तः पश्यन्तु। स्वादः काव्यार्थ संभेदात् आत्मानंद समुद्भवः विकास विस्तार क्षोभ विक्षेपैः स चतुर्विधः। श्रृंगार वीर बीभत्स रौद्रेषु मनसः क्रमात् हास्याद्भुत भयोत्कर्ष करुणाणां तयेव हि अतस्तज्जन्यता तेषाम् अतएवावधारणम्। इदं चतुर्णां रसानां प्रकृतिरसत्वं कथम् इत्यत्र युक्तिः दशरूपकारेण धनञ्जयेन प्रदर्शिता। तत्र युक्तिः का अस्ति? युक्तिः अस्ति यत् शृङ्गारस्य आस्वादे मनसः विकासः भवति, वीरस्य आस्वादे विस्तरः भवति, बीभत्सस्य आस्वादे क्षोभः भवति, रौद्रस्य आस्वादे विक्षेपश्च भवति। अतः विकासम् आश्रित्य हास्यरसः स्वीकृतः। इत्थं रसानां प्रकृति विकृति भावे विषये प्रथमं मतम् इति वर्तते। द्वितीयं मतं विराजते भवभूतेः। भवभूतेः कथयति नहि करुणः एव वस्तुतः मुख्यः रसः वर्तते। करुणादेव अन्ये सर्वे रसाः उत्पद्यन्ते। उत्तररामचरिते तेन प्रतिपादितम् अदृश्यरूपेण जानकी यदा प्रविशति तदा तत्र करुणदशायां करुणस्य शरीरधारिणी मूर्तिरिव सा प्रविशति। एवं मध्ये तत्र उत्तररामचरिते द्रष्टुं शक्यते यत् अनेके रसाः तत्र अभिव्यक्ताः शृङ्गारादयः। अन्ते च सीतायाः ततः रामात् वियोगः एव भवति। तत् करुणः एव रसः वर्तते। यथा समुद्रस्य जलमेव बुद्बुदस्य आकारं बिभर्ति, एवं तरङ्गस्य आकारं बिभर्ति, आवर्तानाम् आकारं बिभर्ति, तथैव करुणः एव वर्तते प्रधानभूतः रसः इति तत्र प्रतिपादितं वर्तते। एको रसः करुण एव निमित्तभेदात् भिन्नः पृथक् पृथगिवाश्रयते विवर्तान् आवर्त बुद्बुद तरङ्गमयान् विकारान् अम्भो यथा सलिलमे वही तत् समस्तम्। भोजराजः प्रकृति विकृति भाव विषये भोजस्य तृतीयं मतम् इति वक्तुं शक्यते। तन्मते रसः अस्ति शृङ्गारः एव मुख्यः। तस्मादेव सर्वे रसारत्यादयः भावाश्च जायन्ते। स शृङ्गारः अस्ति अहङ्काररूपः इति पूर्वमेव भवद्भिः श्रुतमेव भवेत्। भोजेन शृङ्गारप्रकाशे अहङ्काररूपः रसः मुख्यरूपेण प्रतिपादितः। तत्र भोजेन उक्तं शृङ्गारमेव रसनाद् रसमामनामः। अहङ्कारः एव सर्वत्र सहृदये रस्यते आस्वाद्यते। अतः रसः शृङ्गार एव विराजते इति तस्य मतं। विश्वनाथेन साहित्यदर्पणे रसे सारश्चमत्कारः सर्वत्राप्यनुभूयते तस्मादद्भुतमेवाह कृति नारायणो रसम्। एवं अद्भुत एव रसः प्रकृतिरसः। अन्ये रसास्तु वर्तन्ते विकृतयः। एवं भक्तिसम्प्रदाये वैष्णवैः भक्तिः एव प्रधानरूपेण मुख्यरूपेण प्रकृतिरूपेण रसमुक्तः। रसशब्देन भक्ति एव प्रतिपादितः। रसस्य उद्भवः
विकासश्च विचारितः। तत्र रसस्य महत्त्वं काव्ये किं वर्तते एवं रसस्य उद्गमः, रसस्य विकासः, रसस्य भेदाः, रसस्य प्रकृतिविकृतयः एते ये सन्ति तेषाम् उपरि विचारः कृतः। रसशब्दस्य के अर्थाः भवन्ति, शृङ्गारादयः, वीर्यादयः, रसशब्दस्य यावन्तः अर्थाः भवन्ति तेषां विषयेपि किमपि प्रतिपादितं। वेदादौ रसशब्दस्य कः अर्थः, काव्यशास्त्रीय रसस्य मूलं वेदः कथं वर्तते इत्यपि यत्र प्रतिपादितं। रसस्य स्वरूपं यत् प्रतिपाद्यते स्थायी भावरूपः रसः वर्तते, एवं अहंकाररूपः रसः वर्तते, अभिमानरूपः रसः वर्तते, बोधरूपः रसः वर्तते, अनिर्वचनीय रत्यादिरूपः रसः वर्तते। एतद् रसस्वरूपविषये नानामतानि सन्ति। एतानि मतानि अत्र मया प्रतिपादितानि। रसस्य आरम्भः वस्तुतः रससिद्धान्तस्य आरम्भः यः अस्ति, तो रससिद्धान्तस्य आरम्भः भरतादेव जातः। रसः रससंख्याविषये, रसस्वरूपविषये मतानि तु बहूनि सन्ति, किन्तु तत्र भरतमुनिः एव प्रमाणरूपेण स्वीकरणीयः, स्वीक्रियते च। एवमस्मिन् पाठे भवन्तः ज्ञातवन्तः यत् कथं रसविषये वेदे वर्तते, कथं रसविषये अलङ्कारशास्त्रेषु वर्तते, रससंख्याविषये, रसभेदविषये के विचाराः तत्र सन्ति इत्यपि भवता ज्ञातं। रसस्यापि महत्त्वं ज्ञातं यत् न हि रसादृते कश्चिदप्यर्थः प्रवर्तते। रसाः अनन्ताः भवन्ति, किन्तु वस्तुतः रसः एक एव आनन्दस्वरूपः। स रसः सहृदयगतः एव स्वीक्रियते। चत्वारि मतानि रसस्वरूपविषये प्रसिद्धानि सन्ति। रसगङ्गाधरे तु 11 मतानि सन्ति, तद्विषयेपि प्रतिपादितवान्, किन्तु चत्वारि मतानि प्रसिद्धानि सन्ति। रससूत्रस्य व्याख्यातारः चत्वारः आसन्, येषां मतम् आश्रित्य रससिद्धान्तविषये चत्वारः वादाः प्रचलिताः जाताः। उत्पत्तिवादः, अनुमितिवादः, भुक्तिवादः, अभिव्यक्तिवादश्च। तत्र अभिव्यक्तिवादः एव समीचीनः वर्तते। रसस्य उद्भटेन वाच्यतापि स्वीक्रियते, किन्तु ध्वनिवादिभिः वाच्यता तस्य निरस्यते। स्वशब्दवाच्यत्वनामकः तत्र दोषः उच्यते। एवं रसस्य उद्गमः, तस्य विकासश्च कथं जातः इति संक्षेपेण अत्र मया विचारितः।